परिग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। भां अङ्गुष्ठाभ्यां नमः। भीं तर्जनीभ्यां नमः। बूं मध्यमाभ्यां नमः। बैं अनामिकाभ्यां नमः। बौं कनिष्ठिकाभ्यां नमः। बः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। भां हृदयाय नमः। भीं शिरसे स्वाहा। भूं शिखायै वषटे। बैं कवचाय हुं। बौं नेत्रत्रयाय वौषटे। बः अस्त्राय फटे। भूर्भुवः।